वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निक महाभाष्ये नवमाह्निके अनिनस्मन् ग्रहणानि अर्धवता चानर्थकेन च तदन्त विधिं प्रयोजयन्ति इति परिभाषां वृद्धिर्यस्य चदादीनि च एं प्राचां देशे इति सूत्राणि च पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति अनिनस्मन् ग्रहणानि अर्धवता अनर्धकेन च तदन्त विधिं प्रयोजयन्ति इति प्रथमः अंशः। द्वितीयः अंशः यस्मिन् विधिस्तदादावल्ग्रहणे तदन्त विधेः अपवादतया यत्र सप्तम्यन्तं विशेषणं भवति तत्र तदादिविधिः। तृतीयः अंशः वृद्धिर्यस्याचामादिः तद्वृद्धम् इति सूत्रस्य व्याख्यानं सूत्रस्थ पदानां सार्थक्य प्रदर्शनम्। चतुर्थः अंशः अस्य सूत्रार्थस्य न्यूनता परिहारः। पंचमः अंशः च्यदादीनि च इति सूत्रस्य व्याख्यानम्। अन्तिमः अंशः एं प्राचां देशे इति सूत्रव्याख्यानम्। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः अलैवानर्धकेन तदन्त विधिः इति किल पूर्वमुक्तम्। एवं तदन्त विधिः उक्ता वर्तते। तस्य अपवादभूत परिभाषा आरभ्यते। अनिनस्मन् ग्रहणानि अर्धवता च अनर्धकेन तदन्त विधिं प्रयोजयन्ति इति परिभाषा। अल्लोपोनः अन् वर्तते। इन् हन् इन् वर्तते। अत्वसन्तस्य च धातोः अस्। मनः तत्र मन् वर्तते। एतानि अर्धवता अनर्धकेन च तदन्त विधिं लभन्ते इति परिभाषायाः अर्थः। तदन्त संज्ञापवादः यस्मिन् विधिस्तदादावल्ग्रहणे इति। अल्बोधके सप्तम्यन्ते विशेषणे तन्निमित्तकं कार्यं तदादौ परतः अपि बोध्यम् इति परिभाषायाः अर्थः। अनन्तरं वृद्धिर्यस्याचामादिः इत्यादीनि सूत्राणि पाठ विवरण संदर्भे व्याख्यायन्ति। अनिनस्मन् ग्रहणानि अर्धवता चानर्थकेन तदन्त विधिं प्रयोजयन्ति इति परिभाषा। अलैव अनर्धकेन तदन्त विधिरिति वचनस्य अनर्धकेन यदि तदन्त विधिः तर्हि अलैव इति नियमार्थतया अनर्थ वर्ण समुदायेन तदन्त विधिः न भवति इति किल पूर्वमुक्तम्। तस्य च अपवादतया अनिनस्मन् ग्रहणानि अर्धवता चानर्थकेन तदन्त विधिं प्रयोजयन्ति इति परिभाषा उच्यते। अनिनस्मनां ग्रहणं यैस्तानि अनिनस्मन् ग्रहणानि। अल्लोपोनः इन् हन् पूषार्यम्नां शौ अत्वसन्तस्य च धातोः मनः इत्यादिषु अनादीनि सन्ति। तानि अर्धवता अनर्धकेन च तदन्त विधिं प्रयोजयन्ति। अर्धवता अनर्धकेन इति उभयत्र प्रकृत्यादिभ्य उपसंख्यानं प्रकृत्या चारु अभेदे तृतीय। प्रयोजयन्ति इति निवृत्त प्रेषणात् धातोः निच् प्रत्ययः। अतः प्रयोजयन्ति इत्यस्य को अर्थः प्राप्नुवन्ति इत्यर्थः।
అర్థవదనర్థక అభిన్నాని అల్లోపోనః ఇత్యాది సూత్ర ఘటకాని అన్ ఇస్ అస్ మన్ పదాని తదంత విధిం ప్రాప్నువంతి ఇది పరిభాషాయాః అర్థః. ఉదాహరణం రాజృధాతుః ఔనాదికః కనిన్ ప్రత్యయः కృతः. కనిన్ ప్రత్యయాంతే రాజన్ శబ్దే అన్ అర్థవాన్ భవతి. శోధాతోః మనిన్ ప్రత్యయः కృతः సామన్ తత్ర మనః అర్థవత్వం పరంతు అనర్థకः భవతి. రాజ్ఞా సామ్నా ఉభయత్ర అన్నంతత్వేన అర్థాత్ అర్థవత అనర్థకేన చ తదంత విధిర్భవతి ఇత్యుక్తత్వేన అల్లోపోనః ఇతి అల్లోపః అత్ర సిద్ధః. అత ఇనిఠనౌ ఇతి ఇని ప్రత్యయాంతః దండిన్ శబ్దః. తత్ర ఇన్ అర్థవాన్ దండః అస్యాస్తి దండిన్ ఇన్ అర్థవాన్ వాచోగ్మిని వాగ్మి గ్మిని ప్రత్యయాంతః వాగ్మిన్ శబ్దః. తత్ర గ్మిన్ ప్రత్యయేపి ఇన్ వర్తతే పరంతు ఇన్ అనర్థకः. దండినౌ వాగ్మినౌ ఉభయత్ర ఇన్నంతత్వేన అర్థాత్ అర్థవత అనర్థకేన చ తదంత విధిః. ఇన్నంతత్వేన ఇన్ హన్ పూషార్యం నాం షౌ షావేవ ఉపధాయాః దీర్ఘః. షౌ జశ్శోః షిః నపుంసకే. అయం నియమః సిద్ధః. एवं अन्यः सर्वधातुभ्यो सुन् इति असुन् असुन् प्रत्ययान्तः सुपयस् शब्दः. सुपयस् तत्र अस् अर्थवान् भवति. सुपयस् श्रुधातोः श्रुरीभ्यां तुट् च उनादिसूत्रेण असुन् प्रत्ययः कृतः तुडागमः सुस्रोतस् शब्दः. अत्र अस् अनर्थकः. सुपयाः सुश्रोताः परन्तु अर्थवता अनर्थकेन च तदन्त विधेः सत्वेन उभयत्र अत्वसन्तस्य च धातोः इति दीर्घः सिद्ध्यति. पृध्वादिभ्यः यमनिज्वा यमनिच् सुप्रथिमन्. एवं सर्वधातुभ्यो मनिन् सुशर्मन्. एकत्र यमनिच् अन्यत्र मनिन् उभयत्र मनः इति नीब्निषेधः सिद्ध्यति. मन्नन्तत्वेन उभयत्र नीब्निषेधः सिद्ध्यति. यस्मिन् विधिस्तदा दावल्ग्रहणे इति वचनम्. यस्मिन् इति सप्तम्यन्तस्य अनुकरणम्. यस्मिन् इति अल्ग्रहणे इत्यनेन विशेषणत्वेन सम्बध्यते. अल् गृह्यते येन तत् अल्ग्रहणम्. करणे ल्युट् प्रत्ययः अल्बोधके इत्यर्थः. विधिः विधीयते इति विधिः कर्म साधनः. विधिशब्देन कार्यम् उच्यते. एवञ्च अल्बोधके सप्तम्यन्ते विशेषणीभूते तन्निमित्तकः विधिः तदादौ परतः बोध्यः इति. तदन्त विधेः अयम् अपवादः. परन्तु एकः न्यायः वर्तते. उत्सर्गसमानदेशाः अपवादाः. उत्सर्गः येन विधिस्तदन्तस्य अपवादः यस्मिन् विधिस्तदादावल्ग्रहणे इति. उत्सर्गसमानदेशाः अपवादाः इत्युक्तत्वेन विशेष्य सन्निधाने एव उत्सर्गस्य प्रवृत्त्या अपवादोऽपि नाम यस्मिन् विधिस्तदादावल्ग्रहणे इत्यपि तदादिविधिरपि तत्रैव इको यणचि
इत्यत्र विशेष्य सन्निधानं नास्ति अतः तत्र तदादिविधिः न भवति अचिष्णु धातु भ्रुवां इवोर्यङ् वङ्गौ अचि इति सप्तमी प्रत्यये इत्यपि सप्तमी अचीति प्रत्यये इत्यस्य विशेषणम् अर्थात् सप्तम्यन्तं विशेषणम् विशेषणत्वात् तदादि विधिः अजादौ प्रत्यये इत्यर्थः अजादौ प्रत्यये इत्यर्थलाभेन श्रियौ श्री औ तत्र इयं प्रवर्तते एवं श्री अस् अजादि प्रत्ययः तत्रापि इयं प्रवर्तते श्रियौ इत्यत्रेव श्रियः अजादि प्रत्यय परत्वेन अचिष्णु धातु भ्रुवाम् इति सूत्रेण इयङ्गादेशः सिद्ध्यति अस्याः यस्मिन् विधिस्तदादावल्ग्रहणे इति वचनस्य प्रवृत्तौ स्वरूपसति सप्तमी निमित्तं भवति अर्थात् सप्तमी श्रवणं यत्र वर्तते सप्तम्यर्थस्य अपेक्षा तत्र नास्ति सप्तमी श्रवणमात्रेण इदं वचनं प्रवर्तते एकम् उदाहरणं पश्यन्तु नेड्वशि कृति वशि इत्यत्र सप्तम्याः षष्ठ्यर्थत्वेपि वशि इति सप्तम्यन्तं विशेषणं तदादिविधिः तत्र प्रवर्तते को वार्थः वशादेः वशादेः आदिग्रहणं तदादिविधिः उभयोः विशेषणविशेष्ययोः सप्तम्यन्तत्वे एव इयं परिभाषा अथवा इदं वचनं प्रवर्तते डस् धुट् डात् परस्य सस्य अत्र तदादिविधिः न भवति सी इति सप्तमी श्रवणं वर्तते परन्तु उभयोः सप्तम्यन्तत्वम् अत्र नास्ति अतः तदादिविधेः प्रसक्तिः नास्ति अनन्तरं सूत्रं व्याख्यायते वृद्धिर्यस्याचामादिः तद्वृद्धम् इति वृद्धिः यस्या अचाम् आदिः तत् वृद्धम् इति पदविभागः यस्या इत्यनेन समुदायः उच्यते कुतः अचाम् इत्युक्तं समुदायस्यैव अचामादिः सम्भवति अतः यस्या इत्यनेन समुदायः ग्राह्यः वृद्धिर्यस्याचामादिः तद्वृद्धम् इत्युच्यते अतः संज्ञासूत्रम् इदम् संज्ञनिर्देशाय यस्य इति समुदायः यस्य इति वचनम् अपेक्ष्यते वृद्धिर्यस्याचामादिः तद्वृद्धम् तच्छब्देन समुदायस्य परामर्शः अचाम् निर्धारणे षष्ठी आदिपदं वर्तते किल आदिशब्दः उपक्रमार्थे वर्तते अर्थात् प्रथमतः उच्चारितः इत्यर्थः अचाम् इति यद्यपि बहुवचनं वर्तते जातौ बहुवचनम् अतः द्वयोरपि ग्रहणं वर्तते अचाम् अचोः अतः शाला माला तत्र अच् द्वयं वर्तते तत्रापि वृद्धसंज्ञा भवत्येव अत्र पदानां सार्थक्यं वृद्धिर्यस्याचामादिः इत्युच्यते वृद्धिग्रहणं मास्तु यस्याचामादिः तद्वृद्धं तावन्मात्रं भवतु यस्य अचामादिः तद्वृद्धं यदि तावन्मात्रमुच्यते तर्हि अचामादिः भिन्नजातीयः हल् अपि स्वीक्रियते अचामादिः कः भिन्नजातीयः हल् यदि तदादिः तर्हि तस्यापि वृद्धसंज्ञा स्यात् तदानीं दत्त रक्षित इत्यादीनां वृद्धत्वेन तेभ्यः अणं बाधित्वा
छप्रत्ययः प्रसज्येत अयं दोषः। अतः एतद्वारणाय किमुक्तं वृद्धिग्रहणम् अत्र प्रोक्तं वर्तते। यस्य ग्रहणं किमर्थम् इति प्रश्नः। यस्य इति नास्ति तर्हि अजामादिः तद्वृद्धं वृद्धिः इति पदमस्ति। वृद्धिः अजामादिः इति यस्य इति अभावे तर्हि को वा दोषः इत्युक्तौ यस्येति व्यपदेशाय। कस्य व्यपदेशः? संज्ञिनः व्यपदेशः। अर्थात् संज्ञिनः बोधाय यस्य इत्युक्तं। नाम समुदायः संज्ञी, वृद्धम् इति संज्ञा। अन्यथा यस्याचामादेः तत् इति अस्ति, तत्पदेन तत्र आकांक्षा वर्तते। किं तत्र तत्पदेन परामर्ष्टुं शक्यते? अतः यस्य इति संज्ञिबोधाय तत्पदं गृहीतम्। यदि तत् इति पदमपि नास्ति तर्हि वृद्धेरेव वृद्धसंज्ञा प्रसङ्गः। वृद्धेरेव वृद्धसंज्ञा प्रसङ्गः अयं दोषः। अनन्तरम् अज्ग्रहणं किमर्थम् इति प्रश्नः। अज्ग्रहणं मास्तु तर्हि को दोषः समाधीयते? वृद्धिर्यस्यादिः तद्वृद्धं तावन्मात्रमुच्यते। वृद्धिर्यस्यादिः तद्वृद्धं एतावन्मात्रं यदि स्यात् तर्हि ऐतिकायनः औपगवः। ऐतिकायनः यस्य आदिः तद्वृद्धं, यस्य आदिः वृद्धिः ऐ औ एतादृशानामेव वृद्धसंज्ञा स्यात्। गार्ग्यशब्दस्य वृद्धसंज्ञा न स्यात्। कुतः? तत्र वृद्धिः आदिः न भवति। अज्ग्रहणं कृतं। कृते अज्ग्रहणे अचां मध्ये यः वृद्धिसंज्ञकः अजेव आदिभूतः इत्यर्थः लभ्यते। अतः गार्ग्य अज्ग्रहण अनन्तरम् अचां मध्ये यः वृद्धिसंज्ञकः अजेव आदिभूतः, गार्ग्य सोऽपि तादृशः, तस्यापि वृद्धसंज्ञा सिद्ध्यति। आदिग्रहणं किमर्थम् इति प्रश्नः। वृद्धिर्यस्याचां तद्वृद्धं तावन्मात्रम् उच्यते। यदि तावन्मात्रं स्यात् तर्हि सभासंनयन शब्दस्य वृद्धिमत्वम्, अर्थात् भकार अनन्तरम् आकारः वर्तते, सोऽपि स्वीक्रियते। तर्हि वृद्धिमत्वेन वृद्धसंज्ञा स्यात्। तदानीं सभासंनयने भवः वृद्धत्वेन छप्रत्ययः प्रसज्येत। आदिग्रहणं कृतं। कृते आदिग्रहणे यत्र वृद्धेः आदित्वं न तु अनादित्वं तस्यैव ग्रहणं। सभासन्नयन शब्दस्य सकार अनन्तरम् अकारः एकः वर्तते, सः वृद्ध्यात्मकः न भवति। अतः सभासन्नयन शब्दस्य वृद्धसंज्ञा नास्ति। अचाम् इति षष्ठ्यन्तं पदम्। तर्हि को वा अर्थः स्यात्? अचां मध्ये, अर्थात् हल अघटितानाम् अचां मध्ये इति। यत्र हल अघटिताः अचः वर्तन्ते तत्रैव अस्य सूत्रस्य प्रवृत्तिः वक्तव्या। यत्र हलन्तरिताः अचः वर्तन्ते
तत्र इदं सूत्रं न प्रवर्तेत इत्यभिप्रायेण शङ्कते न हि अचां सन्निवेशः इति। तत्र उच्यते वृद्धसंज्ञायाम् अजसन्निवेशात् अनादित्वम् इति। वृद्धसंज्ञायाम् अजसन्निवेशात् अनादित्वम् अर्थात् वृद्धत्वनिबन्धनं नाम वृद्धत्वप्रयुक्तं यत् कार्यं वर्तते तत् कार्यं प्रातिपदिकस्यैव। एवञ्च प्रातिपदिकसम्बन्धित्वेन प्रातिपदिकं कीदृशं भवति? अज्जल् समुदायात्मकं भवति। तत्र अचां सन्निवेशः पौर्वापर्येण अचां सन्निवेशः नैः भवति। अचां पौर्वापर्येण अवस्थानं तत्र न भवति। एवञ्च अज्जलोः उभयोः अवश्यं ग्रहणम् इति अङ्गीकार्यम्। एवमाक्षेपे समादधाति ननु चैवं विज्ञायते अजेवादिः अजादेः इति। अज्जल् समुदायः वर्तते, परन्तु अचां मध्ये अजपेक्षया यस्य वृद्धिः आदिः स एव गृह्यते। गार्ग्य अज्जल् समुदायः अचां मध्ये गा आकारः वर्तते, ग्र्य अकारः वर्तते। अज्जल् समुदाये अचां मध्ये अजपेक्षया यस्य वृद्धिः आदिः गा आकारः आदिः, अतः वृद्धसंज्ञा प्रवर्तते एव, दोषः नास्ति इत्युक्ते पुनः आक्षिपति एवं तर्हि इहैव प्रसज्येत। यत्र आदिभूतः वृद्ध्यात्मकः वर्तते तत्रैव प्रसज्येत। कुत्र? औपगवीयाः औकारः आदिभूतः वर्तते तत्रैव स्यात्। इह न स्यात्। कुत्र न स्यात्? गार्गीयाः इति। आक्षेपं परिहरति एकान्तादित्वं तर्हि विज्ञायते इति। एकान्तादित्वं तर्हि विज्ञायते। एकान्तः अवयवः, एकान्तादित्वम् अवयवानाम् आदित्वम् अर्थात् यस्य प्रातिपदिकस्य अवयवाः अचः तेषामादिः वृद्धिः, तेषामादिः वृद्धिः तद्वृद्धम् इत्यर्थः आगच्छति। अवयवाः अचः, अवयवेषु मध्ये आदिभूतः यः वृद्ध्यात्मकः भवति तद्वृद्धम् इत्यर्थेन गार्गीयः गार्ग्य इत्यस्यापि वृद्धत्वेन वृद्धसंज्ञा प्रयुक्तं कार्यं तत्र प्रवर्तते, अतः दोषः नास्ति इति। यस्य अज्रूप आदिः वृद्धिः इति एकः पक्षः, तत्र यथा तथा यस्य प्रातिपदिकस्य अवयवानाम् अजाम् आदिः वृद्धिः इति पक्षेपि दोषः प्रदर्श्यते। एकान्तादित्वे च सर्वप्रसङ्गः इति। एकान्तादित्वे च सर्वप्रसङ्गः, यस्य अवयवानाम् आदिः वृद्धिः तद्वृद्धम् इति स्वीकारे केषाञ्चित् अचाम् आदित्वं स्वीक्रियते, तर्हि पुनः सभासन्नयन शब्दादौ अतिप्रसङ्गः वृद्धसंज्ञाप्रसङ्गः इति दोषः आक्षिप्तः, दोषः प्रदर्शितः। समादधाति अजाकृतिनिर्देशात् समाधानमुच्यते।
अजाकृति निर्देशात् अजाम् इति आकृतिः निर्दिश्यते, अजाकृतिः विवक्ष्यते। मध्ये हलः सन्ति तथापि मध्ये हलाकृतिः वर्तते, तथापि यस्य शब्दस्य सकल अजपेक्षया वृद्धिः आदिः तद्वृद्धम्। एवञ्च हलाकृतेः सत्वेपि अजाकृतेः विवक्षितत्वेन प्रकृते सभासन्नयनादौ दोषः नास्ति। तर्हि मध्ये हलः सन्ति किल, हल्भिः व्यवधानं वर्तते इत्युक्तौ व्यञ्जनस्य अविद्यमानत्वं, यथा अन्यत्र व्यञ्जनम् अविद्यमानवत् भवति, स्वरविधौ यथा व्यञ्जनम् अविद्यमानवत् भवति तथा प्रकृतेऽपि व्यञ्जनस्य अविद्यमानवद्भावः। यस्याचामादेः इति वृद्धसंज्ञायाः न्यूनता आगच्छति। न्यूनता परिहाराय कतिचन वचनानि अत्र पठ्यन्ते। एकं वचनं वा नामधेयस्य वृद्धसंज्ञा वक्तव्या, नामधेयस्य विकल्पेन वृद्धसंज्ञा वक्तव्या इति। देवदत्तीयाः दैवदत्ताः इति। छप्रत्यये देवदत्तीयाः, दैवदत्ताः अन्प्रत्यये दैवदत्ताः। एवं गोत्रोत्तरपदस्य वृद्धसंज्ञा वक्तव्या इति। कंबलचारायणीयाः, चारायणः इत्युक्तौ नडादित्वात् फक्। कंबलप्रियः चारायणः कंबलचारायणः, तस्य छात्राः वृद्धाच्छः कंबलचारायणीयाः, एवमेव ओदनपाणिनीयाः इति। अयमेव विषयः योऽयम् उक्तः सः न्यासान्तरेण प्रदर्श्यते। कथं? गोत्रान्ताद्वा असमस्तवत् प्रत्ययो भवति इति। गोत्रान्ताद्वा असमस्तवत् समासे यथा तथा इति। अर्थात केवलात् गोत्र प्रत्ययान्तात् वृद्धात् यः प्रत्ययः भवति सः तद् गोत्र प्रत्ययान्तात् समासादपि भवति। असमस्तवत् समासादपि तत् प्रवर्तते इति। सर्वत्र गोत्र प्रत्ययान्तात् समासात् असमस्तवत् प्रत्ययः भवति इति पूर्वमुक्तम्। सर्वत्र अर्थात गोत्र प्रत्ययान्तात् समासात् असमस्तवत् प्रत्ययः भवति इत्युक्तम्। तर्हि आक्षेपः क्रियते सर्वत्र एतत् प्रवर्तते वा इति शङ्कायां वचनमुच्यते जिह्वाकाच्य हरितकाच्य वर्ज्यम् इति। एतदुभयं वर्जयित्वा कतस्य गोत्रापत्यं? काच्यः। जिह्वाचपलः काच्यः, जिह्वाकाच्यः। हरितवर्णः काच्यः, हरितकाच्यः। एतदुभयं वर्जयित्वा ततः गोत्रोत्तरपदस्य च इति वृद्धसंज्ञापक्षः। गोत्रोत्तरपदस्य च इति किल वृद्धसंज्ञा उक्तं पूर्वं। गोत्रोत्तरपदस्य च इति वृद्धसंज्ञा उक्ता। गोत्रान्ताद्वा असमस्तवत् इति अन्यः पक्षः। असमस्तवत् समासेपि इति। अनयोः पक्षयोः कः ज्यायान् इति संशयः जातः। संशये समादधाति गोत्रान्ताद्वा असमस्तवत् इति यद्वचनं वर्तते तदेव ग्राह्यम्।
असमस्तवत् समासेपि तत्सिद्ध्यति इति नाम वृद्धसंज्ञा सिद्ध्यति इति। किं सिद्ध्यति? पैङ्गलकान्व्याः पैङ्गलकान्वाः पैङ्गलकान्वाः कन्वस्य गोत्रापत्यं यैं प्रत्यये कान्व्यः इति। पिङ्गलश्चासौ कान्व्यश्च पिङ्गलकान्व्यः तस्य छात्राः। केवलात् कान्व्यशब्दात् कन्वादिभ्यो गोत्रे इति यथा अन् भवति तथा तदन्तसमासादपि अन् प्रवर्तते। अत्र छः आपद्यते। केवलात् कान्व्यशब्दात् कन्वादिभ्यो गोत्रे इति अन् भवति तथा तदन्तसमासादपि अन् प्रवर्तते न तु छप्रत्ययः। अतः पैङ्गलकान्वाः यदि वृद्धसंज्ञा स्यात् तर्हि छप्रत्ययः प्रसज्येत। अयं दोषः। अतः किं वक्तव्यं? गोत्रान्तात् असमस्तवत् समासेपि सः प्रवर्तते इति। कान्व्यशब्दात् कन्वादिभ्यो गोत्रे इति अन् प्रत्ययः प्रवर्तते तुल्ययुक्त्या। तदन्तादपि अन् प्रत्यय एव भवति। परन्तु गोत्रोत्तरपदस्य च इति पक्षे वृद्धसंज्ञायां छप्रत्ययः प्रसज्येत। अयं दोषः। अतः अनयोः पक्षयोः कः पक्षः युक्तः? गोत्रान्ताद्वा असमस्तवत् इति पक्षः युक्तः। च्यदादीनि च इति अन्यत् सूत्रम्। अनेन सूत्रेण च्यदादीनां वृद्धसंज्ञा विधीयते। अत्र सूत्रे यस्याचामादि इति अनुवर्तते नाम सम्पूर्णं नास्ति, आदिग्रहणम् अनुवर्तते। एवञ्च आदिग्रहणानुवृत्तौ यदि यदि यस्याचामादिः इति पदम् अनुवर्तेत तदानीं दोषः उच्यते। अर्थात् आदिग्रहणानुवृत्तौ यस्य आदिः च्यदादिः तद्वृद्धम् इत्यर्थः भवेत्। यस्य आदिः च्यदादिः तथा सति तव पुत्रः त्वत्पुत्रः तस्य छात्राः तत्र च्यदाद्यादित्वेन वृद्धसंज्ञा यदा वृद्धसंज्ञा वर्तते तदानीम् अनं बाधित्वा छप्रत्ययः प्रवर्तेत। अयं दोषः। एवं यत्र इष्यते त्वात् पुत्रः त्वदीयः मदीयः तत्र च्यदाद्यादित्वं नास्ति तर्हि तत्र छप्रत्ययः न भवेत् इति आदिग्रहण अनुवृत्ति पक्षे दोषः उक्तः। यदि आदिग्रहणं नानुवर्तते तर्हि येङ् प्राचां देशे इति उत्तरसूत्रेपि तस्य अनुवृत्तिः न स्यात्। तत्र तद्ग्रहणं कर्तव्यम्। यदि अनुवर्तते इत्युच्यते तर्हि च्यदादीनि च इत्यत्रापि यस्याचामादिः इत्यस्य अनुवृत्तिः तदानीं त्वत्पुत्रः तव पुत्रः त्वत्पुत्रः मम पुत्रः मत्पुत्रः च्यदाद्यादित्वेन भवदुक्तरीत्या वृद्धसंज्ञा स्यात् तर्हि छप्रत्ययः प्रसज्येत। इदं न सिद्ध्येत् इति दोषः उक्तः। यदि आदिग्रहणम् अनुवर्तते तदानीमपि दोषः, यदि आदिग्रहणं नानुवर्तते तर्हि तद्ग्रहणं तत्र कर्तव्यम् इति पक्षद्वयेपि दोषः उक्तः।
इदानीं समादधाति सम्बन्धमनुवर्तिष्यते इति। सम्बध्यते इति सम्बन्धं कर्मणि घञ् वृद्धिग्रहण सम्बद्धम् आदिग्रहणं येङ् प्राचाम् इति सूत्रे अनुवर्तते। येङ् यस्याचामादिः तद्वृद्धम् च्यदादीनां वृद्ध्यात्मकत्वाभावेन तत्र सम्बन्धः नास्ति। यत्र आवश्यकता वर्तते यत्र अवसरः वर्तते तत्र सम्बध्यते। लौकिकः दृष्टान्तः कश्चित् अरण्यं गच्छति अरण्यमार्गेण ग्रामं गच्छति तर्हि कान्तारे समुपस्थिते समूहं सहायत्वेन स्वीकरोति तैः साकं गच्छति। यदा निष्क्रान्तकान्तारः तदा सार्धं त्यजति स्वतन्त्रतया गच्छति। तद्वत् यत्र अवसरः वर्तते तत्रैव सम्बध्यते यत्र अवसरः नास्ति तत्र न सम्बध्यते। येङ् प्राचां देशे इति अन्यत् सूत्रम्। येङ् यस्याचामादिः तत् प्राचां देशाभिधाने वृद्धसंज्ञं भवति इति। अत्र शैशिकेष्विति वक्तव्यम् इति वार्तिककृता इदं वार्तिकम् आरब्धम्। येङ् प्राचां देशे इति वृद्धसंज्ञा शैशिकेषु इति वक्तव्यम्।